जय श्रीराम। यथा प्रत्यूषसमये चतुर्णां सागराम्भसां पूर्णैर्घटैः प्रतीक्षध्वं तथा कुरुतु वानराः यथा प्रत्यूषसमये चतुर्णां सागराम्भसां पूर्णैर्घटैः प्रतीक्षध्वं तथा कुरुतु वानराः यथा प्रत्यूषसमये चतुर्णां सागराम्भसां पूर्णैर्घटैः प्रतीक्षध्वं तथा कुरुतु वानराः। एवमुक्ता महात्मानो वानरा वारणोपमाः उत्पेतु गगनं शीघ्रं गरुडा इव शीघ्रगाः एवमुक्ता महात्मानो वानरा वारणोपमाः उत्पेतु गगनं शीघ्रं गरुडा इव शीघ्रगाः एवमुक्ता महात्मानो वानरा वारणोपमाः उत्पेतु गगनं शीघ्रं गरुडा इव शीघ्रगाः। जाम्बवांश्च हनूमांश्च वेगदर्शी च वानरः ऋषभश्चैव कलशज्ञलपूर्णानथानयन् जाम्बवांश्च हनूमांश्च वेगदर्शी च वानरः ऋषभश्चैव कलशज्ञलपूर्णानथानयन् जाम्बवांश्च हनूमांश्च वेगदर्शी च वानरः ऋषभश्चैव कलशज्ञलपूर्णानथानयन् नदीशतानां पञ्चानां जलं कुम्भेषु चाहरन् नदीशतानां पञ्चानां जलं कुम्भेषु चाहरन् पूर्वात् समुद्रात् कलशं जलपूर्णमथानयत् सुषेणः सत्त्वसम्पन्नः सर्वरत्नविभूषितं पूर्वात् समुद्रात् कलशं जलपूर्णमथानयत् सुषेणः सत्त्वसम्पन्नः सर्वरत्नविभूषितं पूर्वात् समुद्रात् कलशं जलपूर्णमथानयत् सुषेणः सत्त्वसम्पन्नः सर्वरत्नविभूषितम्।